Hare Krishna, everyone. We are learning Rama Raksha Stotram. We have completed learning 30 verses. Today we will be learning the 31st verse onwards. All of you repeat after me. Dakshine दक्षिणे Lakshmano लक्ष्मणो Yasya यस्य Vame Cha वामे च Janakatmaja जनकात्मज Purato पुरतो Marutir मारुतिर्यस्य Tam Vande तं वन्दे Raghunandanam. रघुनन्दनम् चार पार्ट में डिवाइड करके लेट अस लर्न. दक्षिणे लक्ष्मणो यस्य दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मज वामे च जनकात्मज पुरतो मारुतिर्यस्य पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम्. तं वन्दे रघुनन्दनम् दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मज दक्षिणे लक्ष्मणो यस्य जनकात्मज पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम्. पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम् वामे च जनकात्मज दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मज पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम्. Hare Krishna, voice is breaking. Yes, Prabhuji. I can't hear anyone. Can you repeat all of you one more time? दक्षिणे लक्ष्मणो यस्य जनकात्मज मारुतस्य तं वन्दे रघुनन्दनम्. Let us see the translation. Let us salute Rama, who has Lakshmana on his right, Sita on his left, and Hanuman in the front. Dakshine Lakshmano Yasya दक्षिणे लक्ष्मणो यस्य Dakshine Lakshmano Yasya Vame cha Janakatmaja Vame cha Janakatmaja Purato Marutiryasya पुरतो मारुतिर्यस्य Purato Marutiryasya Tam Vande Raghunandanam. तं वन्दे रघुनन्दनम्. वन्दे रघुनन्दनम्. दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मज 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 पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम्. पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम्.
पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम् पुरतो वन्दे रघुनन्दनम् दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मज पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम् दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मज पुरतो मारुतिर्यस्य वन्दे रघुनन्दनम् दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मज पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम् दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मज पुरतो मारुतिर्यस्य रघुनन्दनम् Verse number 32. लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथम् कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये. Translation. Let us surrender to Lord Rama, who is praised by the entire universe, very brave in the battlefield, has lotus-like eyes, chief of the Raghu dynasty, compassionate and extremely merciful. लोकाभिरामं रणरङ्गधीरं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं राजीवनेत्रं रघुवंशनाथं
कारुण्यरूपं करुणाकरं तं కారుణ్యరూపం కరుణాకరం कारुण्यरूपं करुणाकरं तं కారుణ్యరూపం కరుణాకరం తం श्रीरामचन्द्रं शरणं प्रपद्ये శ్రీరామచంద్రం శరణం ప్రపద్యే श्रीरामचन्द्रं शरणं प्रपद्ये శ్రీరామచంద్రం శరణం ప్రపద్యే लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये కారుణ్యరూపం కరుణాకరం శ్రీరామచంద్రం कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये पूरा श्लोक लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये శ్రీరామచంద్రం శరణం Next shloka is devoted to Lord Hanuman, which is also a famous shloka. Probably we have learned in some other context. Anyway, we will learn it again here now. Manojavam Marutatuల్య వేగం జితేంద్రియం బుద్ధిమతాం వరిష్టం వాతాత్మజం వానరయూథముఖ్యం శ్రీరామదూతం శరణం ప్రపద్యే మనోజవం మారుతతుల్య వేగం జితేంద్రియం బుద్ధిమతాం వరిష్టం వాతాత్మజం వానరయూథముఖ్యం శ్రీరామదూతం శరణం ప్రపద్యే మనోజవం మారుతతుల్య వేగం జితేంద్రియం బుద్ధిమతాం వరిష్టం
మనోజవం మారుతతుల్య వేగం మారుతతుల్యం వేగం జితేంద్రియం జితేంద్రియం మదాంబరిష్టం వరిష్టం వాతాత్మజం వానరయూథముఖ్యం శ్రీరామదూతం శరణం ప్రపద్యే. వాతాత్మజం వానరయూతముఖ్యం శ్రీరామదూతం శరణం ప్రపద్యే. మనోజవం మారుతతుల్య వేగం జితేంద్రియం బుద్ధిమతాం వరిష్టం వాతాత్మజం వానరయూథముఖ్యం శ్రీరామదూతం శరణం ప్రపద్యే. మనోజవం మారుతతుల్య వేగం జితేంద్రియం వరిష్టం వాతాత్మజం వానరయూథం శరణం ప్రపద్యే. Let us surrender to Lord Hanuman, who has won over his mind, has speed equal to wind god, has control over his indriyas, is greatest among knowledgeable, is the son of wind god, is the chief of the army of monkeys, and is Sri Rama's messenger. మనోజవం మారుతతుల్య వేగం మనోజవం మారుతతుల్య మనోజవం మారుతతుల్య వేగం వేగం జితేంద్రియం బుద్ధిమతాం వరిష్టం వరిష్టం Prabhuji can't hear you. Can you hear me? Now we can hear you. Prabhuji can't hear you. Hare Krishna, can you hear me? Now we can hear you. Yes, Prabhu. जितेन्द्रियं बुद्धिमतां वरिष्ठं जितेन्द्रियं बुद्धिमतां वरिष्ठं जितेन्द्रियं बुद्धिमतां वरिष्ठं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूतमुख्यं वातात्मजं वानरयूथमुख्यं वातात्मजं वानरयूतमुख्यं श्रीरामदूतं शरणं प्रपद्ये श्रीरामदूतं शरणं प्रपद्ये श्रीरामदूतं शरणं प्रपद्ये श्रीरामदूतं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं मनोजवं जितेन्द्रियं वरिष्ठं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं मनोजवं वरिष्ठं वातात्मजं वानरयूतमुख्यं श्रीरामदूतं शरणं प्रपद्ये
वातात्मजं श्रीरामदूतं शरणं वातात्मजं वानरयूतमुख्यं श्रीरामदूतं शरणं प्रपद्ये वातात्मजं वानरयूतं श्रीरामदूतं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूतमुख्यं श्रीरामदूतं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूतमुख्यं श्रीरामदूतं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूतमुख्यं श्रीरामदूतं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं श्रीरामदूतं शरणं Verse number 34. कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखं वन्दे वाल्मीकि कोकिलम् कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकि कोकिलम् कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकि कोकिलम् कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकि कोकिलम् कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। I keep singing this sweet and melodious lettered Ramanamam. Salutations to sage Valmiki, who sang melodiously on Lord Rama like a cuckoo bird and gave us the gift of Ramanamam. Kujantam Rama Rameti Kujantam Rama Rameti Kujantam Rama Rameti Kujantam Rama Rameti Madhuram Madhuraksharam Madhuram Madhuram Madhuraksharam Aruhya Kavita Shakham
आरुह्य आरुह्य कविता शाखाम् आरुह्य वन्दे वाल्मीकि कोकिलम् वन्दे वाल्मीकिकोकिलम् वन्दे वाल्मीकि कोकिलम् वन्दे वाल्मीकिकोकिलम् कूजन्तं राम रामेति मधुरं मधुराक्षरम् कुञ्जन्तं राम रामेति मधुरं मधुराक्षरम् कूजन्तं राम रामेति मधुरं मधुराक्षरम् कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकि कोकिलम् आरुह्य शाखां वन्दे वाल्मीकिकोकिलम् आरुह्य कविता शाखां वन्दे वाल्मीकि कोकिलम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम् कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकि कोकिलम् कुञ्जन्तं राम रामेति मधुराक्षरम् कविता शाखां वन्दे वाल्मीकिकोकिलम् कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकि कोकिलम् कूजन्तं राम रामेति मधुराक्षरम् कविता शाखां वन्दे वाल्मीकिकोकिलम् आज सीखा हुआ चारों श्लोक एक बार मेरे से पारायण होगा 31 to 34. All of you please listen. दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मज पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम् लोकाभिरामम् रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकि कोकिलम्. All of you repeat after me. Hare Krishna, Hare Krishna, हरे कृष्णा हरे कृष्णा Krishna Krishna, Hare Hare, कृष्ण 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 हरे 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 Hare Rama, Hare Rama, हरे हे राम राम हरे हरे राम राम Rama Rama, Hare Hare.